सौंदर्यलहरी श्लोक 91 ते 100। पदन्यासक्रीडा परिचयमिवारब्धुमनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितच्छलादाचक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छच्छाया घटितकपटप्रच्छदपटः त्वदीयाणां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपुलशोभाकुचतटे भृशं तन्वी मध्ये पृथुरुरुसिजारोहविषये जगत्त्रातुं शम्भोः जयति करुणा काचिदरुणा कलङ्ककस्तूरी रजनिकरबिम्बं जलमयं कलाभिकर्पूरैः मरकतकरण्डं निबिडतम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरम्भः ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानां सुलभा तथा हेते नीताः शतमखमुखाः सिद्धिमतुलां तव द्वारोपान्तस्थितिभिरणिमाद्याभिरमराः कलत्रं वैद्धात्रं कति कति भजन्ते न कवयः श्रियो देव्या को वा न भवति पतिकैरपि धनैः महादेवं हित्वा तव सति सतीनां चरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदो हरेपत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलं प्रकृत्यामूकानाम् अपि च कविताकारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसतां सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येन वपुषा चिरं जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियं तव जननि वाचां स्तुतिरियं तव जननि वाचां स्तुतिरियं तव जननि वाचां स्तुतिरियम्।